ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಸರ್ವ ಸಮಸ್ತ ಯೂಟ್ಯೂಬ್ ಚಾನೆಲ್ಗೆ ಸರ್ವರಿಗೂ ಪ್ರೀತಿಯ ಸ್ವಾಗತ. ಶ್ರೀ ಖಡ್ಗ ಗಾಯತ್ರಿ ಮಂತ್ರ. ಓಂ ತೀಕ್ಷ್ಣದಂಷ್ಟ್ರಾಯ ವಿದ್ಮಹೇ ನೀಲವರ್ಣಾಯ ಧೀಮಹಿ ತನ್ನಃ ಖಡ್ಗಃ ಪ್ರಚೋದಯಾತ್. ಓಂ ತೀಕ್ಷ್ಣದಂಷ್ಟ್ರಾಯ ವಿದ್ಮಹೇ ನೀಲವರ್ಣಾಯ ಧೀಮಹಿ ತನ್ನಃ ಖಡ್ಗಃ ಪ್ರಚೋದಯಾತ್. ಓಂ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्. ॐ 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 तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि
तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ
तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि
तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ॐ तीक्ष्णदंष्ट्राय विद्महे नीलवर्णाय धीमहि तन्नः खड्गः प्रचोदयात्। ದಯವಿಟ್ಟು ಈ ಎಲ್ಲಾ ಶ್ಲೋಕಗಳನ್ನು ದಿನನಿತ್ಯ ಅಭ್ಯಾಸ ಮಾಡುತ್ತಾ ನಿಮ್ಮ ಬಂಧು ಬಾಂಧವರೊಂದಿಗೆ ಈ ವಿಡಿಯೋನ ಹಂಚಿಕೊಳ್ಳಿ. ಈ ವಿಡಿಯೋನ ನೋಡ್ತಾ ಇರುವಂತ ಎಲ್ಲರೂ ದಯವಿಟ್ಟು ಲೈಕ್ ಮಾಡಿ, ಶೇರ್ ಮಾಡಿ, ಕಮೆಂಟ್ ಮಾಡಿ. ಹೊಸದಾಗಿ ನೋಡ್ತಾ ಇದ್ರೆ ದಯವಿಟ್ಟು ಸಬ್ಸ್ಕ್ರೈಬ್ನ ಮಾಡ್ಕೊಳ್ಳಿ. ಧನ್ಯವಾದಗಳು. ನಮಸ್ಕಾರ. ಸರ್ವೇ ಜನಾಃ ಸುಖಿನೋ ಭವಂತು. ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು.